सौन्दर्यलहरी विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्ध्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसो जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्या क्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितं सुधामप्यास्वाद्या प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमगाध्याधिविशदः करालं यत्क्ष्मेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं परिहर पुरः कैटभविदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटं प्रणम्ये श्वेतेषु वृषभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः कृणिभिरनिमाद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिं चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनं स्थितस्तत्तत्सिद्धि प्रसवरपरतन्त्रैः पशुपतिः पुरस्त्वर्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातेतरदिदं शिवः शक्तिः कामः क्षितिरधरवीशीतकिरणः स्मरोऽहं सशक्रः तदनु च परामारहरयः हमीहृल्लेखाभिः तिसुभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं हृतयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्ता मणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अतः शेषशेषी तयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वहि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमहितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचेनामविषये निरालोके लोके निवसति हि भालोकभुवने विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानौ व्यवसितां यह्यो कान्त्या यान्त्याः शशिकिरणसारोप्य सरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्नीलत्संवित् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं
यदालापादष्टा दशगुणितविद्या परिणतिः यदा धत्ते दोषात् गुणमखिलमप्यह्पयहिव तव स्वाधिष्ठाने उत वहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वं तं शक्त्या तिमिरपरिपन्तिस्फुरणया स्फुरन्नानारत्ना भरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनं तवाधारे मूले सहसमययालास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जग्ने जनकजननीमज्जगदिदं गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छाया छुरणशबलं चन्द्रशकलं धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनं घनस्निग्धं लक्ष्णं चिकुरुनिकरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटी विटपिनां तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्रोतस् सरणिरिव सीमन्तसरणिः वहन्ति सिन्दूरं प्रबलकबरे भारतिमिरा वृषां वृन्दैर्वन्दी कृतमिव नवीनार्ककिरणम् हरालय स्वाभाव्यात् हलिकलवसश्रे विरलकैः परीतं ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ते स्मरदहनचक्षुर्मधुलिहाः ललाटं लावण्या ज्योतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्न्यासात् उभयमपि सम्भूय च मितः सुधालेपस्योतिः परिणमतिराकाहिमकरः भ्रुवौ भूग्ने किञ्चित् भुवनभयभङ्गव्यसिनिनि त्वधीये नेत्राभ्यां मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मौष्ठौ च स्थगयति निगूढान्तरमुमे अहसो ते संयं तव नयनमर्कात्मकतया क्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिः धरदलित एवाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीं विशाला कल्याणी स्फुटरुचिरयोध्या कुवलहैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नामा व्यवहरणयोग्या विजयते कवीनां सन्दर्भ स्तवकमकरन्दैकरसिकं कटाक्षाव्याक्षेपा भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूया संसर्गात् अलिकनयनं किञ्चिदरुणम्